नमो नमः। मम नाम मानसीरण। अहं केन्द्रीय संस्कृत विश्वविद्यालये श्री महाराजा रणवीर सिंह परिसरे शिक्षाशास्त्री द्वितीय वर्षस्य छात्रा अध्यापिका अस्मि। मम कक्षानुक्रमाङ्कः 88। अद्य मम विषयः अस्ति प्राचीनभारते पर्यावरणसंरक्षण उपायाः। प्रकृति मानवजीवनस्य आधारभूता अस्ति। वायु, जल, भूमि, वन, पशवः एते सर्वे मिलित्वा पर्यावरणं निर्मान्ति। प्राचीनभारते मानवाः प्रकृति मातृरूपेण मन्यन्ते, तथा तस्य संरक्षणं सकर्तव्यम् इति आगच्छन्ति। तेषां जीवनशैली प्रकृतिसम्मता आसीत्। तत्र पर्यावरणसंरक्षण स्वाभाविकता एव क्रियते। प्राचीनभारते पर्यावरणसंरक्षण उपायाः। प्रथमः भवति वृक्षपूजा एवं वृक्षारोपणं। भारतीयसंस्कृतौ वृक्षाः देवतारूपेण पूज्यन्ते। अश्वत्थः, वटः, तुलसी इत्यादीनि पूजनं क्रियते। अतः जनाः वृक्षान् छिन्नन्ति स्म, अपि तु अधिकं रोपयन्ति स्म। द्वितीयतः नदीनां संरक्षणं। गङ्गा, यमुना, सरस्वती इत्यादयः नद्यः मातृरूपेण पूज्यन्ते। तासां पवित्रता रक्षितुं जनाः मलिनद्रव्याणि न क्षिपन्ति स्म। वनसंरक्षणं। प्राचीनकाले वनानि पवित्रस्थानानि मन्यन्ते। ऋषयः वनेषु आश्रमेषु निवसन्ति, तस्मात् वनविनाशः निषिद्धः आसीत्। चतुर्थः पशुपक्षिणां संरक्षणम्। अहिंसा परमो धर्मः इति सिद्धान्तेन जनाः पशून् पक्षिणः च हिंसन् सर्वे जीवाः प्रकृतिभागाः इति आसीत्। पञ्चमः भवति जलसंरक्षणं। कूपाः, तडागाः, सरोवराः च निर्मीयन्ते। वर्षाजलस्य सञ्चयः क्रियते। एवं प्राचीनभारते पर्यावरणसंरक्षणं जीवनस्य अनिवार्यः अंशः आसीत्। तेषाम् उपायानाम् अनुसरणेन अद्यापि वयं पर्यावरणं रक्षितुं शक्नुमः। धन्यवादः। नमो नमः।